भद्रं करणीभिः तूर्णयामदेवः भद्रं वसेमाथभियात्रजत्रः स्थिरैरङ्गैश्चुवागुं सतनोभिषेमहि देवी तं यदायुषतमिन्द्रसरदम् अनिति देवः यत्र नक्षत्रजरसन्दनो नामः पुत्राशो यतरो पितरो भवन्ति मानो मध्यालिखतायुगं तो अदिति देवरदितिरन्तरिक्षदि वदिति माता च पिता च पुत्रः विश्वे देवः अदितिर्पञ्चजन अदितिर्जातम् अदिति जर्निकत्वं दुःशान्तिः अन्तरिक्षगं शान्तिः पृथ्वी शान्तिरापः शान्तिः रोधदयः शान्ति वनस्पतयः शान्ति विश्वे देवः शान्ति ब्रह्म शान्ति सर्वगं शान्ति श्यामा शान्तिः सभयायतो यतः शमीहसे ततो अभयं करो शक्तः करो प्रजा भयो भयन्नः पशुभ्यः सुशान्ति भवन्तु ॐ गणानं त्वा गणपतिं धरामहे प्रियानं त्वा प्रियपतिं धरामहे निधीनं त्वा निधिपतिं धरामहे वसो मम आहम जानि गर्वतं त्वं जासि गर्वतं अम्बे अम्बिके अम्बालिके नमानयतिका शतस्रकां सुभद्रिकां कम्पिलवासनी अम्बा अनामिकारं उठा से चढ़ाई करे जीवन शरणनारायणाधिपतये नमः बोलो नमः लक्ष्मी नारायणाभ्यां नमः सच्चिदा पुराणाभ्यो नमः मातृपितृ जनकमलेभ्यो नमः इष्ट देवताभ्यो नमः कुल देवताभ्यो नमः